हरिः ओम श्रीश्च ते लक्ष्मीश्च पत्न्या बहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तम् इषणन्निकानामुम् इकान सर्वलोकम् इकान विद्युद्दापसमप्रभा मृगपतिः स्कन्दस्थितां भीषणाम् कन्याभिः करबालकेटविलसद्धस्ताभिरासेविताम् हस्तैश्चक्रगदासिकेटविशिखां चापं गुणं तर्जनीं बिभ्राणामनलातिकां शशिधरां दुर्गां त्रिनेत्रां भजे। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायं पूजा परिपूर्णार्थे विलेपनार्थे चन्दनं समर्पयामि। श्रीगण्डं चन्दनं